लोकसभायाम् अद्य द्वे मुख्यविधेयके सूचीबद्धे यत्र रक्षासेवासम्बद्धविधेयकमपि सम्मिलितं वर्तते। राज्यसभायाम् अद्य मरीन् एड्स् टू नेविगेशनम् इति विधेयकं सदनमध्ये प्रस्तोष्यते। वार्ताहरसूचनानुसारेण गोपनीयान्वेषणविषयमधिकृत्य विधिमन्त्रिणः अश्विनी वैष्णवस्य वक्तव्यमपि सूचीबद्धं कृतमस्ति। मालदीवस्य विदेशमन्त्री संयुक्तराष्ट्रस्य 76तमीय महासभायाः निर्वाचिताध्यक्षः अब्दुल्ला शाहिदः गतदिवसे नवदिल्लीं सम्प्राप्तः। एतद् यात्रान्तर्गतम् अन्ताराष्ट्रिय बहुपक्षीय क्षेत्रीय द्विपक्षीय विषयेषु मन्त्रणा सम्भाविता। राष्ट्रीय सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् 54,00,041 कोटितोप्यधिकानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि। अपरत्र देशे विगते अहोरात्रावधौ 42,000 महामार्याः नवानि प्रकरणानि पुष्टिं गतानि। देशस्य नैकेषु भागेषु प्रावृट् अधुना काठिन्यं जनयन्ती अस्ति। अनया कुत्रचित् जलौघस्थितिः क्वचित् च पर्वतीयक्षेत्रेषु भूस्खलनं जायते। ऋतुविभागानुसारेण मुम्बय्याम् अतिभीषणवृष्टिपातस्य अनुमानं प्रकटितम्। केन्द्रीय क्रीडामन्त्रिणा अनुराग सिंह ठाकुरेण ओलम्पिक क्रीडायाः क्रीडकाणाम् उत्साहवर्धनाय सञ्चारतन्त्रपटले हमारा विक्ट्री पंच इत्यभियानं समारब्धम्। असौ चीयर फॉर इंडिया इत्यभियानस्य जनान्दोलने संवर्धनाय जनान् निवेदितवान्। अभिवादे अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। संसदः प्रावृट् सत्रे अद्य महत्वपूर्णविधेयकानि प्रस्तोष्यन्ते। लोकसभायाम् अद्य द्वे मुख्यविधेयके सूचीबद्धे यत्र रक्षासेवासम्बद्धविधेयकमपि सम्मिलितं वर्तते। सहैव यन्त्रागार नियमनसंशोधनविधेयकमपि चर्चायै लोकसभायाम् अद्य प्रस्तोष्यते। राज्यसभायाम् अद्य मरीन् एड्स् टू नेविगेशनम् इति विधेयकं सदनमध्ये प्रस्तोष्यते। सममेव वार्ताहरसूचनानुसारेण गोपनीयान्वेषणविषयमधिकृत्य विधिमन्त्रिणः अश्विनी वैष्णवस्य वक्तव्यमपि सूचीबद्धं कृतमस्ति। मालदीवस्य विदेशमन्त्री संयुक्तराष्ट्रस्य 76तमीय महासभायाः निर्वाचिताध्यक्षः अब्दुल्ला शाहिदः गतदिवसे नवदिल्लीं सम्प्राप्तः। स्वीय त्रिदिवसीय यात्रान्तर्गतम् अब्दुल्ला शाहिदः अद्य प्रधानमन्त्रिणा नरेन्द्रमोदिना विदेशमन्त्रिणा नैकैः गणमान्यैश्च सह मन्त्रणां विधास्यति। एतद् यात्रान्तर्गतम् अन्ताराष्ट्रिय बहुपक्षीय क्षेत्रीय द्विपक्षीय विषयेषु मन्त्रणा सम्भाविता। देशे कोरोना प्रबंधन विषये राजनीतिः प्रचण्डायते। राज्य सर्वकारैः प्रदत्तानां विवरणानाम् आधारे केन्द्र प्रशासनेन विज्ञापितं यत् देशे प्राणवायु अभावे न कस्यापि मृत्युः सञ्जाता। कांग्रेस दलं समेत्य नैकैः विपक्षिदलैः एतद् विषयमधिकृत्य राजनीतिकवक्तव्यानि प्रदत्तानि। सममेव भाजपादलेन राजनीतिकदलानां महामारी विषये एतानि वक्तव्यानि कट्वालोचितानि। मंगलवासरे केन्द्रप्रशासनेन विपक्षिदलप्रवक्तृभिः केन्द्रप्रशासनस्य एतद् वक्तव्यं संवेदनहीनम् अभिलक्षितं। तत्रैव भाजपादलीयप्रवक्ता संबित पात्रा प्रोक्तवान् यत् संवेदनहीनविपक्षिदलानि प्राणवायुसदृशसंवेदनशीलविषयेषु राजनीतिं कुर्वन्ति। पात्रा प्रोक्तवान् यत् कांग्रेसराज्यैः प्राणवायुः अभावे जातस्य मृत्योः न किमपि विवरणं प्रदत्तमस्ति। राष्ट्रीय सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् 54,00,041 कोटितोप्यधिकानि
कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि। देशे साम्प्रतं यावत् 18,41,40,000,000 कोरोना सूच्यौषधानि जनेभ्यः वितरितानि सन्ति। स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् गतदिने 34,00,000 जनाः सूच्यौषधं स्वीकृतवन्तः। अपरत्र देशे विगते अहोरात्रावधौ 42,000 महामार्याः नवानि प्रकरणानि पुष्टिङ्गतानि। अनुक्रमम् एतत् 26 दिनम् आसीत् यदा प्रकरणानां दैनिकप्रतिशतता 1.91 समङ्किता। अत्रान्तरे भूयोपि 9,43,000 रोगपीडिताः स्वस्थाः सञ्जाताः। इत्थं स्वस्थता प्रतिशतता समेध्य 97.63 संवृत्ता। संतोषदा सूचना अस्ति यत् साप्ताहिकी सक्रिय प्रतिशतता पञ्चमितादपि न्यूना 2.10 वर्तते। इदानीम् उपचाराधीनानां संख्या 22,000,400 अवशिष्टा अस्ति। गतदिने संक्रमणात् 500 जनाः मृत्युमुपगताः सन्ति। भारतीय आयुर्विज्ञान परिषदनुगुणं देशे कोरोना परीक्षणानि अपि जवीयस्या गत्या समनुष्ठीयन्ते। गतदिने 17,00,000 कोरोना परीक्षणानि संवृत्तानि। समेत्य देशे साम्प्रतं यावत् 44,00,00,000 कोरोना परीक्षणानि संवृत्तानि। देशस्य नैकेषु भागेषु प्राविड् अधुना काठिन्यं जनयन्त्यस्ति। अनया कुत्रचित् जलौघस्थितिः क्वचिच्च पर्वतीयक्षेत्रेषु भूस्खलनं सञ्जायते। अनेन लोकाः त्रस्ताः सन्ति। मुम्बईनगरं भवतु, शिमला वा, बिहारं भवतु, पश्चिमबङ्गालं वा, सर्वत्र जलमग्नता अस्ति। जलवायु विभागानुसारेण प्रायः अधिकेषु राज्येषु अतिवृष्ट्या प्रभावः यथावत् भवितुम् अर्हति। ऋतुविभागानुसारेण मुम्बय्याम् अतिभीषणवृष्टिपातस्य अनुमानं प्रकटितं। विज्ञापितं महाराष्ट्रस्य पूर्वी विदर्भक्षेत्रेषु भण्डारा, चन्द्रपुर, गडचिरोली, यावत्माल क्षेत्रेषु अतिभीषणवर्षणं पूर्णतया सम्भावितम्। त्रीणि अन्यानि राफेल विमानानि वायुसैन्यकेन्द्रात् गतसायंकाले भारतं सम्प्राप्तानि। भारतीय वायुसैन्यबलेन ट्वीट द्वारा विज्ञापितं यत् संयुक्त अरब अमीरातस्य वायुसैन्यबलेन एतेषु विमानेषु वायुमध्ये एव द्रव्येन्धन प्रपूरणस्य सुविधा प्रदत्ता आसीत्। भारतेन एतत् सहयोगं भूरि प्रशंसितम्। उपराष्ट्रपतिः एम वेंकैया नायडुः प्रोक्तवान् यत् अन्तर्जालीय शिक्षा पारंपरिक कक्षागत शिक्षणस्य स्थानं नैव ग्रहीतुं शक्नोति। ओपी जिन्दल वैश्विक विश्वविद्यालयेन आयोजितं वैश्विक विश्वविद्यालय सम्मेलनं सम्बोधयता उपराष्ट्रपतिना भणितं यत् भविष्ये अन्तर्जालीय कक्षागत शिक्षणयोः मेलनेन नूतनं शिक्षा आदर्श स्वरूपं विकसितं स्यात्। Virtual education cannot be substitute for conventional classroom teaching and learning. Therefore, in the near future, we need to explore the possibility of a hybrid teaching model by combining the best practice of offline and online education to get the optimum learning outcomes, a model which the learner and the teacher would find both interactive and interesting. It should provide students with a knowledge base that prepares them to learn independently and creatively. Through proactive critical thinking, learners should be molded into readers in their chosen fields so that eventually they evolve into drivers of social change. सम्मेलनं सम्बोधयता केन्द्रीय शिक्षा मन्त्रिणा धर्मेन्द्र प्रधानेन प्रतिपादितं यत् देशे अन्तर्जालीय शिक्षणं सममेव कक्षागत शिक्षणम् उभे सार्धं प्रचलिष्यतः। असौ प्रोक्तवान् यत् भविष्य योजना निर्माणे अस्माभिः अन्तर्जालीय शिक्षण व्यवस्थायामपि ध्यानं प्रदद्यात्। COVID-19 pandemic, we have ushered in an era of digital learning. The mode of pedagogy is going to stay, giving away to hybrid method of learning and knowledge dissemination. Our future planning, therefore, needs to fill a digital divide that currently prevails. With the advent of National Education Technology Forum, we will have the requisite technological boost to upgrade our pedagogy and learning outcomes. It will act as a force multiplier.
गंगा मेकांग सहयोगस्य एकादशीयं मन्त्रिमण्डलस्तरीयोपवेशनं भारतस्य षड् आसियानदेशानां मितः अभूत्। अस्मिन् सम्मेलने परस्परं सहयोगसंवर्धनाय चर्चा सञ्जाता। गंगा मेकांग नद्योः तटेषु विद्यमानानां देशानां परस्परं योजनाय अस्य संगठनस्य आरम्भः 2000तमे वर्षे जातः। 20-वर्षपूर्त्यवसरे इदम् उपवेशनं समायोजितम्। अवसरेऽस्मिन् विदेशव्यवहारमन्त्रिणा डॉक्टर एस जयशंकरेण अस्य संगठनस्य सर्वसदस्याः शुभकामनावचोभिः वर्धापिताः। मैत्रीं संगठनं सहयोगं च वर्धितुं सदस्यदेशेषु परस्परं गाढसम्बन्धान् विनिर्मातुम् अन्तर्जालीय आवागमनं परागमनं च सुलभायितुं क्षेत्रे वस्तूनां लोकानाम् आवागमनं वर्धनाय गंगा मेकांग तटवर्ती क्षेत्रेषु आवश्यकानां मूलभूतसुविधानां निर्माणम् अपि च निर्धनतोन्मूलने सक्रियरूपेण सहभागकर्तॄणां प्रोत्साहनं पंचकार्यसमूहेषु शिक्षा पर्यटनं संस्कृतिः कार्ययोजना संचारः च वर्तन्ते। कोरोना संक्रमण कारणेन स्थगनं सम्मुखीकुर्वत्यः टोक्यो ओलम्पिक स्पर्धाः वर्षं यावत् विलम्बेन समारब्धाः। जापान देशस्य राजधान्यां प्रवर्तमानासु 32तम ओलम्पिक स्पर्धोद्घोषः बुधवासरे जुलै मासस्य 21 दिनाय प्रातः महिलावर्गस्य सॉफ्टबॉल इति क्रीडया जातः, यत्र प्रथमा स्पर्धा जापान ऑस्ट्रेलिया देशयोः अभवत्। सहैव 18+200तमे वर्षे बीजिंग ओलम्पिक स्पर्धानाम् अनन्तरं प्रथमवारम् एषा क्रीडा पुनः ओलम्पिक स्पर्धासु सम्मिलिता। ध्यातव्यमस्ति यत् ओलम्पिक स्पर्धानाम् औपचारिकारम्भः 23 दिनाङ्के अर्थात् श्वः भविष्यति। केन्द्रीय क्रीडामन्त्रिणा अनुराग सिंह ठाकुरेण ओलम्पिक क्रीडायाः क्रीडकानाम् उत्साहवर्धनाय सञ्चारतन्त्रपटले हमारा विक्ट्री पंच इत्यभियानं समारब्धम्। असौ चीयर फॉर इंडिया अभियानस्य जनानन्दरूपे संवर्धनाय जनान् निवेदितवान्। इंडिया इंडिया, यह है मेरी टीम और ये रहा टोक्यो ओलंपिक्स में हमारी टीम के खिलाड़ियों का मनोबल बढ़ाने के लिए हमारा विक्ट्री पंच। आइए टोक्यो में इंडिया को रिप्रेजेंट कर रहे भारतीय एथलीट्स का मनोबल बढ़ाएं। आपको करना सिर्फ इतना है, अपने दोस्तों के साथ, अपने परिवार के साथ, अपनी टीम के साथ इंडिया को चीयर करते हुए हमारा विक्ट्री पंच वीडियो बनाएं। आगे 5 लोगों को टैग करिए और चीयर फॉर इंडिया को एक जन आंदोलन बनाइए। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्। सही, सटीक,